गणेशपुराणं क्रीडाखण्ड 12ोऽध्यायः निशाचरस्य वधः। क उवाच ततस्तु सप्तमे वर्षे प्रवृत्तेऽसौ विनायकः स्नात्वा नित्यविधिं कृत्वा मुक्कुटभ्राजिमस्तकः आयुधानि च चत्वारि सिंहारूढो दधारसः अंकुशं परशुं पद्मं पाशं सर्वभयापहम् दण्डाजिने कुण्डले च काञ्चने रत्नसंयुते बिभ्रत्कमण्डलं दर्भान् कौशेयं पीतमुत्तमम् कस्तूरी तिलकं चन्द्रं ललाटे क्षीणतेजसम् मुक्तफलमयीं मालां कण्ठे नाभौ फणीश्वरम् रोदसी कम्पयन्नुच्चैर्जगर्जासौ स्वलीलया मेघस्वन इति भ्रान्त्या चातकाव्याददुर्मुखम् उच्चलन्त्यो महानद्यः शिशिश्चुर्व्योममण्डलम् तदानन्दतुर्भावदिति कश्यपोऽपि च धन्या वयं पूर्वजान इत्यात्मानं प्रशंसतुः एतस्मिन् समये काशी राजोऽप्याश्रममभ्यगात् परस्परालिङ्गनेन मुमोदोस्ते किलास्तदा न्यविशन्तासने सर्वे नमस्कृत्य परस्परम् स्वाध्वन्नं भोजयामास मुनिस्तं षड्रसैर्नृपम् विश्रान्तं परिपप्रच्छ किमागमनकारणम् श्रीमतां दर्शनं नोद्य जातं पुण्ये वशान्नृप पुरोहितस्य मेनत्वं वृत्तान्तं किं गृहीतवान् क उवाच एवं मुनिवच श्रुत्वा जगाद नृपसत्तमः क्षमापराधं मे ब्राह्मन् राज्यकुलितचेतसः पुत्रस्य मे विवाहोऽस्ति त्वामाकारयितुं प्रभो आगतोऽहं मुने जातः कृतार्थस्तव दर्शनात् चल शीघ्रं विवाहं त्वं सम्पाद्य पुनरेवहि न श्लाघ्यो लोकवर्येषु विना चैवागमं तव अहमेव समायातोस्तस्त्वां नेतुम् अहमुने मुनिरुवाच नाहमेष्ये नृपश्रेष्ठ चातुर्मास्य रतोऽधुना पुत्रं नय समर्थं मे यदीच्छसि जनाधिप राजोवाच पुत्रमाज्ञापय मुने गमिष्यावो जवान्वितो एवं नृप वच श्रुत्वा मुनिपुत्रमथ ब्रवीत् वचोऽनुरोधात् राज्ञोऽस्य प्रेषये त्वां विनायक विद्यमाने तु महति दुःखे विरहजेतव तामाज्ञां शिरसा वन्द्य चरणा उभयोरपि माता पित्रोर्बहिरगात् राज्ञाचारोऽपि रथे सोऽपि नत्वा तयोपादौ स्वयमारुरोहे रथम् अजगामादितिस्तं च प्रावधन् नृपसत्तमम् अयं मे बालको राजन् रक्षणीयो निरन्तरम् उत्पातो
जायते तत्र यत्र मे बालको भवेत् अतोऽयं यत्नतो रक्ष्यः पक्ष्मणीव कणीनिका यथा नयसि पुत्रं मे तथात्र त्वं समानय ॐ इत्युक्त्वादितिं राजा प्रणिपत्य विसृज्यत सह तेन ययौ शीघ्रं रथेनानिलरंहस गच्छत रथमार्गेण राज्ञा प्राप्ता महाटवी नरान्तक पितृव्यस्य स्थानं तच्चाति सुन्दरम् रौद्रकेतुर्बलिभ्राता धूम्राक्षो नामतः 10 वर्षसहस्रं स तपस्तेऽप्ये सुदारुणम् सहस्रकिरणं नित्यं नित्यमाराधयन्मुदा प्रार्थयन् सर्वसंहारकरमायुधमुत्तमम् त्रयाणां भुवनानां स इच्छन् वश्यत्वमात्मनः वृक्षस्कन्धालम्बिपादो धूमुको धूममापिबन् एवं बहु गते काले मोघं शस्त्रमुपस्थितम् प्रेषितं भानुना तस्मै राक्षसाय तपस्यते व्योमव्यापी यस्य तेजो ददर्श स विनायकः शीघ्रमुड्डीय जग्राह गरुत्मानीव पन्नगम् तदा विस्मयमापेदे काशीराजो महामणाः तर्कयामास मनसि लाभे हानौ च जीवने नास्ति दैवातिरेकेण निमित्तं भुवनत्रये मम नैवा भवत्प्राप्तिः सहसा तस्य या ज्ञातुं तदस्त्र सामर्थ्यं तोलयित्वा क्षिपच्चसः ऊर्ध्वं गतं तदैवाशो रवं कृत्वा भयानकं धूम्राक्षे पतितं तत्तु स तदैव द्विधाभवत् गण्डशैलाद्रुमस्ताभ्यां कण्डाभ्यां चूर्णिताभ्रशं धनुः 500 पृथ्वी पदभ्यां व्यापीता तदा ततस्तस्य सुतौ ख्यातौ जगनो मणुरेव च शुश्रूषायां रतौ तस्य पितरं वीक्ष्य तादृशम् क्रोधाविष्टौ ददृशतो स्तं विनायकमन्तिके दुद्रुवथो प्रसार्यैवं वक्त्रं कालान्तकोपमम् बटो माणीयपितरं कथं घातितवानसि इत्युच्यतो काशीराजं रोषाविष्टो निशाचर रक्षितोऽसि पुरा पित्रा मम पूर्वं नरान्तकात् तं मारयित्वा यत्नेन कथं जीवसि रे नृप कवच इत्याकर्ण्य नृपवाक्यं चकम्पे भृशविह्वलः तर्कयामास मनसि कथमानीतवानहम् नन्दनं कश्यपस्यैनम् अपस्मारमिव स्थितम् क्रुद्धो नरान्त कश्चिन्मे बलाद्राज्यं ग्रहीष्यति तदा मे रक्षिता कस्यात् ततः शपथमारभत नृपवच एतदर्थं मया नीतो नैवायमर्भक क्वचित् ब्राह्मणेश्वरयोरत्र शपथो मे निशाचरो पुरोहितस्य पुत्रोऽयं विवाहार्थं समाहृतः न विघ्नं कुरुतं तत्र नियतां बालको ह्ययम्
इत्यस्येव चन्तात्ते स मुनिपुत्रो जगादतम् कथं बद्ध्वा शत्रुहस्ते शिशुं मां त्वं प्रयच्छसि अदितिं कश्यपं वापि वधिष्यसि किमुत्तरम् क्रुद्धश्चेत् कश्यपस्त्वां हि कुर्याद्भस्म न संशयः एवं वदति तस्मिंस्तु बालके मुनिनन्दने भक्षितुं तं समायातो बिडालो मूषकं यथा प्रसार्य वदनं बालो घोरं शब्दम् अथाकरोत् चकम्पे च त्रिभुवनं तौ च निःश्वासयोगतः सम्प्राप्तौ मेघपटलं वात्ययैव यथातृणम् मुहूर्तवितये जाते व्यस्तौ द्वौ तौ निपेततुः नरान्तकस्य नगरे जघनो मणोरेव च गिरिशीर्षे गण्डशैलो महाबातेरितौ यथा पतद्भ्यां तच्चरीराभ्यां चूणितानि गृहाणि च मुखहस्तरवा आसन् हाहाकारो महानभूत् किमिदं दूत धावमानाययुस्तदा मृतौ धूम्राक्षतनयो श्रुत्वा सम्यक् व्यलोकयन् रचेतनौ च तौ दृष्ट्वा सावधानावकुर्वत दूतांस्तां ऊचतु सर्वं वृत्तान्तमनुपूर्वशः वधं पितुः काश्यपेया तस्य श्वासान्निपातनम् स गच्छति स्यन्दनेन काशीराजेन संयुतः एवं दूत निशम्यैनं नरान्तकमथाब्रुवन् पितृव्यं निहतं श्रुत्वा सापराधं नरान्तकः ऋषिपुत्रं तथा यान्तं काशीराजेन संयुतं क्रोधेनारक्तनयनः पुरपश्यन् निशाचरान् अज्ञापयात्तमानेतुं सहस्रप्रमीतांस्तदा धृत्वा नेयो मुनेपुत्रो युद्धकृच्छेत्स हन्यताम् काशीराज रथो वापि शीघ्रं गच्छन्तु राक्षसाः आज्ञामात्रेण ते जग्मोस्त्वरया वात्तरंहसः आज्ञामात्रेण ते जग्मोस्त्वरया वात्तरंहसः काश्यपेयं च नृपतिं ददृशुस्ते च तौ च तान् ततो विनायकश्चक्रे भीमशब्दं भयावहम् ततो निशाचरा प्रेतुस्त्यक्ता प्राणांस्तु केचन केचित् पलायिता केचित् भग्नपादा प्रपेदिरे केषाञ्चिन्मस्तका भिन्नाः केचिच्चीर्णोदराशरैः भग्नास्य भग्ननेत्राश्च भग्नोरो बाहवः परे प्रपलाय गथयेतु आगतास्ते नरान्तकम् उदन्त सर्वमाचक्योर्विनायककृतं तदा उदन्त सर्वमाचक्योर्विनायककृतं तदा इति श्रीगणेशपुराणे क्रीडाखण्डे निशाचरवधो नाम 12 अध्यायः।